सर्वेभ्यो नमस्कारः। पीताम्बरं करविराजितशङ्खचक्रकौमोदकी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। पञ्चमः श्लोकः। कोऽसावचिन्त्य महिमा किटिरुत्थितो मे नासापुटात् किमु भवेदचितस्य माया इत्थं विचिन्तयति धातरि शैलमात्रः सद्यो भवन् किल जगर्जिथ घोरघोरम्। तच्छेदः कः असौ अचिन्त्य महिमा किटिः उत्थितः मे नासापुटात् किमु भवेत् अजितस्य माया इत्थं विचिन्तयति धातरि शैलमात्रः सद्यः भवन् किल जगर्जिथ घोरघोरम्। अन्वयः। मे नासापुटात् उत्थितः अचिन्त्य महिमा असौ किटिः कः अजितस्य माया भवेत् किमु धातरि इत्थ विचिन्तयति सति त्वं सद्यः शैलमात्रः भवन् घोरघोरं जगर्जिथ किल। अथ पुनरपि भगवतः वराहमूर्तेः वृद्धिं वर्णयति। धाता इत्थं चिन्तयति। मे नासापुटात् उत्थितः अचिन्त्यमहिमा असौ किटिः कः अजितस्य माया भवेत् किमु इति। मे मम नासापुटात् नासिकाद्वारात् नासारन्ध्रात् उत्थितः समुत्पन्नः अचिन्त्यमहिमा असौ अचिन्त्यः महिमा यस्य सः चिन्तितुमपि अशक्य माहात्म्यः अप्रमेयप्रभावः इति भावः। अचिन्त्यमहिमा असौ अस्मत्पुरोवर्ती किटिः वराहः वराहः सूकरो घृष्टिः कोलः पोत्री किरिः किटिः इति अमरकोशे नामानि। किटिः कः कः स्यात् अजितस्य माया भवेत् किमु अजितस्य भगवतः विष्णोः हरेः माया भवेत् किमु किमु अयं वितर्के। धातरि इत्थं विचिन्तयति ब्रह्मणि इत्थम् अनेन प्रकारेण विचिन्तयति विशेषेण चिन्तयति सति यदा धाता इत्थं चिन्तयन्नासीत् तदा त्वं वराहमूर्तिः भगवान् विष्णुः सद्यः झटिति तत्क्षणं शैलमात्रः शैलप्रमाणशरीरः शैलः पर्वतः शैलमात्रः भवन् शैलमात्रः एवं परिणतः सन् पर्वततुल्यः भवन् घोरघोरं जगर्जिथ अतिभयङ्करं घोरघोरं जगर्जिथ गर्जनं कृतवान्। गर्ज शब्दे इत्यस्मात् लिट्लकारे परस्मैपदे मध्यमपुरुष एकवचनं त्वं जगर्जिथ किल किल अयं वार्तायां प्रसिद्धौ। भागवते श्लोकानाम् अन्वयं पश्यामः। अङ्गुष्ठशिरोमात्रः दृष्टः क्षणात् झटिति गण्डशिलासमः पर्वततुल्यः यज्ञः भगवानेशः यज्ञमूर्तिः भगवानेशः मे मनः खेदयन्नपि स्वित् मम मनः खेदयति किम्। नारायणीय श्लोकसारः। मम नासारन्ध्रात् समुत्पन्नः अप्रमेयप्रभावः असौ वराहः कः अजितस्य हरेः माया भवेत् किमु धातरि इत्थं विचिन्तयति सति वराहमूर्तिः भगवान् विष्णुः झटिति शैलप्रमाणशरीररूपेण परिणतः सन् अतिभयङ्करं गर्जनं कृतवान्। कोऽसावचिन्त्य महिमा किटिरुत्थितो मे नासापुटात् किमु भवेदचितस्य माया इत्थं विचिन्तयति धातरि शैलमात्र सद्यो भवन् किल जगर्जिथ घोरघोरम्। ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। धन्यवादः।